ओम ओं ह्री विष्णुहृदीभ्यां नम ओं क्लीं अमृतानंदे मध्यमाभ्यां नम ओं श्रीं दैत्यमालिनी अनाभ्यां नम ओं तम तेज प्रकाशिनी कनिष्ट नम ओं ह्रीं क्लीं श्रीं ब्राह्मी वैष्णवी महेशरी करतलवृष्टाभ्या हृदय तुम्हारस ओं हृदयाय नम ओं ह्रीं वैष्णवी वैष्णवीशिरसे स्वाहा ओं क्लीं अमृतानंदे शिखाय वशठ ओं श्रीं दैत्यमालिनी कवचाय हुम ॐ तं तेजः प्रकाशिनी नेत्रद्वयाय वौ षट् ॐ ह्रीं क्लीं श्रीं ब्राह्मीं वैष्णवीं अस्त्राय फट् भूर्भुवसुरोमिति दिग्बन्धः ध्यानं ब्राह्मीं च वैष्णवीं भद्रां षड्भुजां च चतुर्मुखां त्रिनेत्रां च त्रिशूलं च पद्मचक्रगदाधरां पीताम्बरधरां देवीं नानालङ्कारभूषितां तेजःपुञ्जधरां श्रेष्ठां ध्यायेद्बालकुमारिकां स्तोत्रम् ओङ्कारलक्ष्मीरूपेण विष्णोहृदयमव्ययं विष्णुमानन्दमध्यस्थं ह्रीङ्कारबीजरूपिणि ॐ क्लीं अमृतानन्दभद्रे सद्य आनन्ददायिनि ॐ श्रीं दैत्यभक्षरधां शक्तिमालिनीशत्रुमर्धिनि तेजःप्रकाशिनीदेवी वरदाशुभकारिणि ब्राह्मी च वैष्णवीभद्रा कालिका रक्तशाम्भवी आकारब्रह्मरूपेण ओङ्कारं विष्णुमव्ययं सिद्धिलक्ष्मीपरालक्ष्मी लक्ष्यलक्ष्मी नमोऽस्तु ते सूर्यकोटिप्रतीकाशम चंद्रकोटिम्रभम तन्मध्ये ब्रह्म रूप व्यवस्थितं ओंकार परमानंदम क्रीते सुखसंपदा मांगल्ये शिवे सर्वार्थ साधिके प्रथमे त्र्यंबका गौरी द्वितीय तृतीये कमला प्रोक्ता चतुर्देशरी पंचमें विष्णुपत्नी चे वैष्णवीधद सप्तमें च वरारोहा वरदायिनी नवमे नव त्रिशूला दशम द एकादशे सिद्धिलक्ष्मीर्द्वादशे ललितात्मिका एतत्स्तोत्रं पठं तं स्त्वां स्तुवन्ति भुविमानवः सर्वोपद्रवमुक्तास्ते नात्र कार्याविचारणा एकमासं द्विमासं वा त्रिमासं च चतुर्थकं पञ्चमासं च षण्मासं त्रिकालं यः पटेन्नरः ब्राह्मणाः क्लेशतो दुःखः दरिद्रापयपीडितः जन्मान्तरसहस्रेषु मुच्यन्ते सर्वक्लेशतः अलक्ष्मीर्लभते लक्ष्मीमपुत्रः पुत्रमुत्तमम् धन्यम यशस्यमायुष्यम वहनी चौरभयेशु च शाकिनी भूत वेताला सर्वव्याधि निपातके राजद्वारे महाघोरे संग्रामे रिपु संकटे सभास्ताने श्मशाने च कारागेहारि बंधने अशेष भय संप्राप्तो सिद्धि लक्ष्मीं जपेन्नरः ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारणं स्तुवन्ति ब्राह्मणा नित्यं दारिद्र्यं न च वर्धते या श्री पद्मवने कदम्ब शिखरे राजगृहे कुंजरे श्वेते चाश्वयुते वृषे च चा युगले यज्ञे च चैवुपस्थिते शङ्के देवकुले नरेन्द्रभवने गङ्गातटे गोकुले सा श्रीस्तवष्टतु सर्वदा मम गृहे सदा निश्चला इति श्रीब्रह्माण्डपुराणे ईश्वरविष्णुसंवादे दारिद्र्यनाशनं सिद्धिलक्ष्मीस्तोत्रं सम्पूर्णम् ॐ श्रीमहालक्ष्मी नमः